सप्तच्छन्दो निधिः सप्तहोत्रः सप्तस्वराश्रयः सप्ताब्धिकेलिकासारः सप्तमात्रनिषेवितः सप्तच्छन्दो मोदमदः सप्तच्छन्दो मखप्रभुः अष्टमूर्तिर्ध्येयमूर्तिरष्टप्रकृतिकारणम् अष्टाङ्गयोगफलभृद्दष्टपत्राम्बुजासनः अष्टशक्तिसमानः श्रीरष्टैश्वर्यप्रवर्धनः अष्टपीठोपपीठः श्रीरष्टमातृसमावृतः अष्टभैरवसेव्योऽष्टवसुवन्द्योऽष्टमूर्तिभृत् अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यहविः अष्टश्रीरष्टसामश्रीरष्टैश्वर्यप्रदायकः नवनागासनाध्यासी नवनिध्यनुशासितः नवद्वारपुरावृत्तो नवद्वारनिकेतनः नवनाथमहानाथो नवनागविभूषितः नवनारायणस्तुल्यो नवदुर्गानिषेवितः नवरत्नविचित्राङ्गो नवशक्तिशिरोद्धृतः दशात्मको दशभुजो दशदिक्पतिवन्दितः दशाध्यायो दशप्राणो दशेन्द्रियनियामकः दशाक्षरमहामन्त्रो दशाशा व्यापिविग्रहः एकादशमहारुद्रैस्तुतश्चैकादशाक्षरः द्वादशद्विदशाष्टादिदोर्दण्डास्त्रनिकेतनः त्रयोदशभिदाभिन्नो विश्वे देवाधिदैवतम् चतुर्दशेन्द्रवरदश्चतुर्दशमनप्रभुः चतुर्दशाद्यविद्याढ्यश्चतुर्दशजगत्पतिः सामपञ्चदश पञ्चदशीशीतांशुनिर्मलः तिथिपञ्चदशाकारस्तिथ्या पञ्चदशार्चितः षोडशाधारनिलयिः षोडशस्वरमातृकः षोडशान्तपदावासिः षोडशेन्दुकलात्मकः कलासप्तदशी सप्तदशाक्षरः अष्टादशद्वीपपतिरष्टादशपुराणकृत् अष्टादशौषधीसृष्टिरष्टादशविधिस्मृतः अष्टादशलिपिव्यष्टिसमष्टिज्ञानकोविदः अष्टादशान्नसम्पत्तिरष्टादशविजातिकृत् एकविंशः पुमानेकविंशत्यङ्गुलिपल्लवः चतुर्विंशतितत्त्वात्मा पञ्चविंशाख्यपूरुषः सप्तविंशतितारेशः सप्तविंशतियोगकृत् द्वात्रिंशद्भैरवादीशश्चतुस्त्रिंशन्महारथः षट्त्रिंशत्तत्त्वसम्भूतिरष्टत्रिंशत्कलात्मकः पञ्चाशद्विष्णुशक्तीशः पञ्चषन्मातृकालयः द्विपञ्चाशद्वपुश्रेणी त्रिषष्ट्यक्षरसंश्रयः पञ्चाशदक्षरश्रेणी पञ्चाशद्रुद्रविग्रहः चतुष्षष्टिमहासिद्धि योगिनी वृन्दवन्दितः नामदेकोनपञ्चाशन्मुरुत्वर्गनिरर्गलः चतुष्षष्ट्यर्थनिर्णेता चतुष्षष्टिकलानिधिः अष्टषष्टिमहातीर्थक्षेत्रभैरववन्दितः चतुर्नवतिमन्त्रात्मा षण्णवत्यधिकप्रभुः शतानन्दः शतधृतिः शतपत्रायतेक्षणः शतानीकः शतमखः शतधारावरायुधः सहस्रपत्रनिलयः सहस्रफणिभूषणः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सहस्रनामसंस्तुत्यः सहस्राक्षबलापहः दशसाहस्रफणिभृत् फणिराजकृतासनः अष्टाशीतिसहस्राद्य
महर्षिस्तोत्रपाठितः लक्षाधारः प्रियाधारो लक्षाधारमनोमयः चतुर्लक्षजपप्रीतश्चतुर्लक्षप्रकाशकः चतुरशीतिलक्षाणां जीवानां देहसंस्थितः कोटिसूर्यप्रतीकाशः कोटिचन्द्रांशुनिर्मलः शिवोद्भवाद्यष्टकोटि वैनायकधुरन्धरः सप्तकोटिमहामन्त्र मन्त्रितावयवद्युतिः त्रयस्त्रिंशत्कोटिसुरश्रेणीप्रणतपादुकः अनन्तदेवतासेव्यो ह्यनन्तशुभदायकः अनन्तनामानन्तश्रीरनन्तोऽनन्तसौख्यदः अनन्तशक्तिसहितो ह्यनन्तमुनिसंस्तुतः